नमः संस्कृताय रघुवंशं द्वितीयः सर्गः +2 द्वितीयवर्षम्। अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच तस्याः खुरन्यासपवित्रपांसो मपांसुलानां धुरिकीर्तनीया मार्गं मनुष्येश्वरधर्मपत्नी श्रुतेरिवार्थं स्मृतिरन्वगच्छत् निवर्त्य राजा दयितां दयालुस्तां सौरभेयीं सुरभिर्यशोभिः पयोधरीभूतचतुःसमुद्रां जुगोपगोरूपधरामिवोर्विं व्रतायतेनानुचरेण धेनोर्न्यषेधिशेषोऽप्यनुयायी वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनः प्रसूतिः आस्वादवद्भिः कबलैस्त्रीणानां कण्डूयनैर्दंशनिवारणैश्च अव्याहतैः स्वेरगतैः सतस्यः सम्राट् समाराधन तत्परोऽभूत् स्थितः स्थितामुच्चलितः प्रयातां निषेधुसीमासनबन्धधीरः जलाभिलाषी जलमाददानां छायेव भूपतिरन्वगच्छत् स न्यस्तचिह्नामपि राजलक्ष्मीं तेजो विशेषानुमितां दधानः आसीदनाविष्कृतदानराजीरन्तर्मदावस्थ इव द्विपेन्द्रः लताप्रतानोद्ग्रथितैः सकेशैरधिज्यधन्वा विचचारदावं रक्षापदेशान् मुनिहोमधेनोर्वन्यान् विनेष्यन्निव दुष्टसत्त्वान् विसृष्टपार्श्वानुचरस्य तस्य पार्श्वद्रुमाः पाशभृता समस्य उदीरयामासुरिवोन्मदाना मालोकशब्दं वयसां विरागैः मरुत्प्रयुक्ताश्च मरुत्सखाभं तमर्चमारादभिवर्तमानम् अवाकिरन् बाललतः प्रसूनैराचारलाजैरिव पौरकन्यः धनोर्भृतोऽप्यस्य दयार्द्रभाव माख्यातमन्तः करणैर्विशङ्कैः विलोकयन्त्यो वपुरा पुरक्षणां प्रकामविस्तारफलं हरिण्यः स कीचकैर्मारुतपूर्णरन्ध्रैः कूजद्भिरापादितवंशकृत्यं शुश्रावकुञ्जेषु यशः स्वमुच्चैरुद्गीयमानं वनदेवताभिः पृक्ततुषारैर्गिरिनिर्झराणा मनोकः कम्पितपुष्पगन्धि तमातपक्लान्तमनातपत्र माचारपूतं पवनः शिशेवे शशामवृष्ट्यापि विना दवाग्नि रासिद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वनं गोप्तरिगाहमाने सञ्चारपूतानि दिगन्तराणि कृत्वा दिनन्ते निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभापतङ्गस्य मुनिश्च धेनुः तां देवतापितृधे क्रियार्था मन्वयौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षाद्विधिनोपपन्ना सा पल्ललोत्तीर्णवराहयूथा न्यावासवृक्षोन्मुखबर्हिणानि
ययौ मृगाध्यासितशाद्बलानि श्यामायमानानि वनानि पश्यन् आपीन भारोद्वहन प्रयत्नाद् दृष्टिर्गुरुत्वाद् वपुषो नरेन्द्रः उभाबलं चक्रतुरञ्चिताभ्यां तपोवनावृत्ति पथं गताभ्याम् वसिष्ठधेनोरनुयायिनं तमावर्तमानं वनिता वनान्तात् पपौ निमेषालसपक्ष्मपङ्क्ति रुपोषिताभ्यामिव लोचनाभ्यां पुरस्कृता वर्त्मनि पार्थिवेन प्रत्युद्गता पार्थिवधर्मपत्न्या तदन्तरे सा विरराजधेनुः दिनच्छपामध्यगतेव सन्ध्या इति पाठ्यक्रमगृहीतो रघुवंश द्वितीय सर्गांशः समाप्तः।